न जानामि योगं जपं नैव पूजा, नतोऽहं सदा सर्वदा शम्भुतुभ्यं। जरा जन्म दुःखौघतातप्यमानं प्रभो पाहि शापान्नमामीश शम्भो। रुद्राष्टकमिदं प्रोक्तं विप्रेण हरतुष्टये, ये पठन्ति नरा भक्त्या तेषां शम्भुः प्रसीदति। इति श्रीमद् रामायणे विप्रकृतं रुद्राष्टकं श्रीशिवार्पणमस्तु। ॐ शान्ति शान्ति।